ब्रह्मजज्ञानं प्रथमं पुरस्तात् विसीमतः सुरुचो वेन आवह स बुद्ध्या उपमा अस्य विष्ठाः सतश्च योनिमसतश्च विवह पिता विराजा वृषभोरयीणाम् अन्तरिक्षं विश्वरूप आविवेश तमर्कैरभ्यर्च्यन्ति वत्सम् ब्रह्मसन्तं ब्रह्मणा वर्धयन्तः ब्रह्मदेवानजनयत् ब्रह्म विश्वमिदं जगत् ब्रह्मणः क्षत्रं निर्मितम् ब्रह्म ब्राह्मण आत्मना अन्तरस्मिन्निमे लोकाः अन्तर्विश्वमिदं जगत् ब्रह्मैव भूतानां ज्येष्ठम् तेन कोऽर्हति स्पर्धितुम् ब्रह्मन् देवास्त्रयस्त्रिगुंशत् ब्रह्मन्निन्द्र प्रजापति ब्रह्मन् हविष्वा भूतानि नावीवान्तः समाहिता चतस्र आशाः प्रचरन्त्वग्नयः इमं नो यज्ञं नयतु प्रजानन् घृतं पिन्वन्नजरगुं सुवीरम् ब्रह्म समिद्भवत्याहुतीनाम् ॐ शान्ति शान्ति शान्तिः।